हरि ओम सुप्रभातम अहम डॉक्टर रविंद्र शतपथी भुवनेश्वरात अपारे काव्य संसारे कविरेव प्रजापति इति अस्य उपरि किंचित वक्तुम इच्छामि। कविस्तु दिव्यदर्शी अतीव निगद्यते कवय क्रांतदर्शिनः साधारण जन यत विचार्य द्रष्टुम अवगंतुम वा न पारयन्ति कभी तत् विशेष दृष्ट्या ज्ञातुम समर्थ भवति। व्याकरण दृष्ट्या अपि कुंग शब्दे इकार प्रत्यय कवि शब्द निष्पत्यते। कुवर्णे कुंग शब्दे इकार प्रत्यय कवि शब्द निष्पद्यते। कवि कोकिल पूजितम वाचः कर्णिषु मधुधारां वर्षयति यथार्थं निगत्यते। अविदित गुणापि सत्कवि भणति कर्णेषु पमति मधुधारां अनधिगत परिमलापि हि हरति दृशं मालती मला। लोकोत्तर चमत्कार वर्णन निपुणम कवि कर्म कवि अस्ति कवि कर्म सुहृदय हृदय आह्लादकम इति सर्पी समालोचके ग्राह्यम सुष्टु तावत मम्मटाचार्येण उक्तम किं कृतम तेन काव्येन किं कांडेन धनुष्मता यत् सुहृदय संलग्न न घूर्णयति यत् शिरः। संसारेषु बहु पदार्था सन्ति बहुदृश्यं च वर्तते परं कवि यथा तत् गृह्णाति अन्ये तथा न गृह्यते। यत्किंचित् कवि मुखारविन्दात् निस्सरति तत् काव्यत्वं गच्छति। कवि कर्म काव्यम् एकदा कुरुञ्च घातकं व्याधं कवि वाल्मीकि अभिशप्तवान् पुनः स तस्य शापः श्लोकत्वम् आपत्यति तेन तस्य श्लोक काव्यम् अभवत् सप्रसिद्ध श्लोक अत्र मया उपस्थाप्यते। मानिषाद प्रतिष्ठां त्वमगमः शाश्वती समा यत्क्रौञ्च मिथुनात् एकमवधिः काममहितम्। अतः कवि काव्य श्रेष्ठः सैव प्रजापतिः यथा विश्वं तस्मै रचते तेनैव परिवर्तते। अतः यथार्थेण उक्तं चारुतया अपारे काव्य संसारे कविरेव प्रजापतिः यथास्मै रचते विश्वं तथेदं परिवर्तते। शृङ्गारी चित्कवि काव्ये जातं रसमयं जगत् सैव वीतरागश्चेत् निरसं सर्वमेव तत्। पुनः विश्वनाथ कविराजेन स्वकीय साहित्यदर्पण ग्रंथरत्ने निगदितमस्ति नरत्वं दुर्लभं लोके नित्या तत्र सुदुर्लभा कवित्वं दुर्लभं तत्र शक्तिः तत्र सुदुर्लभा। अत्र नराणां मध्ये कविः एकं प्रमुखस्थानम् अधिकरोति। समाजस्य गौरवः कविः सः देवतुल्यः अतः पूज्यः अवस्थाभेदेन कवयः दशप्रकारकः। काव्यविद्या स्नातकवि हृदयकवि अन्योपदेशी कविः सेवितकविः घटमानः महाकविः कविराजः आवेशिकः अविच्छेदी संक्रामयिता पुनः शास्त्रकवि काव्यकवि उभयकवि इति भेदेन त्रिविधाः। अपि च रचनाकवि शब्दकः अर्थकवि अलङ्कारकवि भक्तकवि रसकवि मार्गकवि शास्त्रार्थकवि गद्यकवि नाट्यकवि इत्यादि भेदेन कवय बहुधाः विद्वद्वरण्यैः विद्वद्भिः स्वीक्रियन्ते। परन्तु निष्कर्ष अयम् अस्ति यत् कवयः क्रान्तदर्शिनः अपारे काव्यसंसारे कविरेव प्रजापति। जयतु संस्कृतं जयतु कविकुलम्।